योग्निर्वर्तते यस्य अग्नेः कारणात् लोका इमे सर्वे सृष्टाः तम अग्नि मुक्तवान् इति वर्तते। इत्युक्ते अस्माकं वेद प्रमाणं वर्तते सृष्टेः पूर्वं एक अग्निः आसीत्, अग्निद्वारा एव तत् पुनः सृष्टिः सञ्जाता इति। कदाचित् विज्ञानिनः चिन्तयन्तु, अत्र किञ्चित् विज्ञानिनामपि विषयः वर्तते, लोकादिभूतः अग्निरेव वर्तते इत्यादि वयं वेदे तस्य विषयक उल्लेखः अत्र वर्तते। लोकादिमग्नि तद्विषयेपि उक्तवान्, एषः बालकः अतीव मेधावी, अतीव ग्रहणधारणपटुः। बालः इत्युक्ते एव ग्रहणधारणपटुः, ग्रहणधारणपटुर्बालः इति बालस्य निर्वचनं, न तु स्तनन्धयः इत्यपि वर्तते। यः क्षीरं पिबति स एव बालकः न, अपि तु ग्रहणधारणपटुः बालः इति। तद्वद् अत्यन्तग्रहणधारणे समर्थः आसीत्, योग्यस्तु वर्तते नचिकेतः। एषः किं कृतवान्? यद्यद् यमः विस्तरेण प्रतिपादितवान् तत्सर्वं तस्मै द्वितीयदिनेऽपि न, तस्मिन्नेव क्षणे प्रतिकथनं कृत्वा तं तोषितवान्, सर्वं पुनः विनिवेद्य, यमाय विनिवेद्य तस्य प्रीतिं प्राप्तम्। अतः यमः किम् अकरोत्, एकं बोनस् वरमपि दत्तवान्। नाम वरत्रयं खलु, एकं बोनस् आगतम्। बालकाः सम्यक् रूपेण कथयन्ति चेत् अतिरिक्तमपि वरं दत्तवान् यत् अद्य आरभ्य, ततः पूर्वम् अग्निचयनमित्येव नाम आसीत्, अद्य आरभ्य यतः भवान् सम्यक् रूपेण मदुक्तं सर्वं सम्यक् रूपेण गृहीतवान् वर्तते, भवान् योग्यो वर्तते इति कृत्वा अद्य आरभ्य एतद् अग्निचयनरूपः, एषः अग्निचयनरूपो यागः तवैव नाम्ना प्रसिद्धो भविष्यति इति तदारभ्य नचिकेताग्निचयनमिति कथयन्ति। नचिकेताग्निचयनमिति इदानीमपि केचन कुर्वन्ति, अनुष्ठानमपि कुर्वन्ति। बहुविधचयनानि सन्ति, गारुडचयनं वर्तते, नचिकेताग्निचयनं वर्तते, आरुणकेतुकचयनमित्यपि चयनं वर्तते, बहुविधचयनानि सन्ति। चयनमिति यज्ञविशेषः, इदानीं तद्विषये वयं न वदामः। तर्हि तृतीयेन वरेण किम् उक्तवान् इत्युक्ते, एयं प्रेते विचिकित्सा इत आरभ्य उपनिषद्, उपनिषदः प्रारम्भो भवति, एयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चेके एतद्विद्याम् अनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः विंशतिः। विंशतितमः मन्त्रः, प्रेते देहस्य पतनानन्तरं, नाम मरणानन्तरं विचिकित्सा, संशयो वर्तते। लोके जनाः संशयं कुर्वन्ति, कथं संशयं कुर्वन्ति? अस्ति इति एके वदन्ति, न अयमस्ति इति अन्ये वदन्ति। असौ देहपातानन्तरं कोऽपि पदार्थः नावशिष्यते नास्ति इति केषाञ्चन मतम्, अस्ति इति केचन कथयन्ति। एतद्विद्या मनुशिष्टस्त्वयाहम्, त्वया उपदिष्टः, अनुशिष्टः उपदिष्टः, त्वया उपदिष्टः, त्वया बोधितः अहम् एतद्विद्याम्, एतस्मिन् संशये निर्णयम् अवगच्छेयम्, अस्ति वा नास्ति वा, मरणानन्तरम् आत्मा अस्ति अथवा न इति संशयः। एतत् संशयस्य समाधानं सत्यम्, डिपार्ट्मेंट इंचार्ज तो सैव वर्तते मरणस्य यमः, यमस्य चार्ज किं? मरणं खलु। अतः मरण डिपार्टमेंट इत्यस्य इंचार्ज ऑफिसर वर्तते यमः, सैव जानाति मरणानंतरं किं करोति किं न करोति। वयं तु न जानीमः, केपि न जानन्ति मरणानंतरं किमिति, यमस्तु जानाति।
अतः एव यमं तद्विषयक प्रश्नं पृष्टवान् मरणानन्तरम् असो आत्मा वर्तते वा न वा इति एष वरस्तृतीयः इति मरणानन्तरम् आत्मनः अस्ति नास्ति इति विषयकं प्रश्नं पृष्टवान् किञ्चित् अधिकविवरणं नापेक्षते परन्तु सौन्दर्यं समग्रमपि अस्याम् उपनिषदि अत्रैव वर्तते इत आरभ्य बहुदूरपर्यन्तं प्रायः दशमन्त्रेषु कथमपि एनं बालकं प्रलोभ्य यथा अमुं प्रश्नं न पृच्छेत् तथा करोमि इति प्रयत्नं करोति यमः एष बालकस्तु भवतु स एव बालकानां हठोऽपि वर्तते खलु बालकस्तु वर्तते कुमारः कुमाराणां योग्यहठो वा कदाचित् अयोग्यहठो वा हठस्तु हठस्वभावस्तु भवति अतः हठं कृतवान् नैनि अहं जानामि चाक्लेट् पृच्छामि चेत् बिस्केट् ददामि इति वदति न न मम तु चाक्लेट् एव अपेक्षते इति निश्चयं कृत्वा हठं कृत्वा अन्ते मात्रा पित्रा देयमेव भवति क्वचित् बालकानां हठशक्तिः बलीयसी भवति तद्वत् एषोऽपि हठं प्रदर्शयति किमर्थम् उपनिषत् तावता का तावत् दीर्घं वर्णयति न जानीमः परन्तु बहु वर्तते देवैरत्रापि विचिकित्सितं पुरा अरे बालक भवता एव असो संशयः न प्राप्तः इन्द्रादिदेवताः अपि अस्मिन् विषये संशयं कुर्वन्ति देवैः न केव न मनुष्यैः भवांस्तु मनुष्यः अपि च बालकः न त्वादृशजनैः अपि तु पण्डितैः अपि तु सर्वज्ञैः देवशब्दस्य अर्थः ते तु सर्वज्ञा भवन्ति हा तेन तैरपि अत्र संशय एव क्रियते एषः आत्मा वर्तते वा न वा किं रूपोऽसौ आत्मा इत्यत्र संशयो वर्तते न हि सुविज्ञेयम् असौ विषयः सरलतया ज्ञातुं शक्यो नास्ति सुविज्ञेयः ज्ञातुं योग्यः ज्ञेयः विज्ञेयः न सुविज्ञेयः नाम सरलतया ज्ञातुं योग्यो नास्ति अतीव दुरूहः असौ विषयः अनुरेषधर्मः एष आत्मरूपधर्मः धर्मो नाम पदार्थः इत्यर्थे एषः अणुः भवति अत्यन्तसूक्ष्मो भवति अणुः द्रष्टुं न शक्यते परमाणुः अप्रत्यक्षः तद्वत् अन्यं वरं नचिकेतो वृणीष्व एतत् मैनस् कृत्वा एतस्य स्थाने किमपि अन्यं वरं नचिकेतो वृणीष्व मा उपरोत्सीः मां कम्पेल् न करोतु उपरोधो नाम कम्पेलिङ्ग् माम् एक मा इति शब्दस्य माम् इत्यर्थः मां मा इति रूपद्वयं वर्तते अहम् आवां वयं मां मा आवां नौ अस्मान् नः इति रूपद्वयं वर्तते प्रथम मा उपरोत्सीः इति वर्तते खलु एक मा इत्यस्य माम् इत्यर्थः द्वितीय मा इत्यस्य निषेधः अर्थः एवञ्च तत्र तु बिन्दुः नास्ति तत् अव्ययं प्रथम मा शब्दः द्वितीयाविभक्ति एकवचनरूपः द्वितीयमाशब्दः अव्ययः अव्ययशब्दः एवञ्च मां न उपरोत्सीः कम्पेल् न करोतु उपरोधं न करोतु तदेव वदतु इति मा अतिमा सृज एनं माम् अतिसर्जनं न करोतु इत्यपि स एव अर्थः एष समाधानं वदति तत्र चमत्कारो वर्तते एष कीदृशो बालकः इदानीं ज्ञायते देवैरत्रापि विचिकित्सितं किल सौन्दर्यं पश्यन्तु श्रुतेः सौन्दर्यं किल देवताः अपि अस्मिन् विषये चर्चां कुर्वन्ति खलु अस्मिन् विषये न केवलं मनुष्याः न केवलं पण्डिताः अपि तु देवताः अपि संशयमेव खलु कुर्वन्ति भवानेव खलु इदानीम् उक्तवान् तत् ओके तर्हि त्वञ्च मृत्योऽयं न सुविज्ञेयमात्र
मृत्युः मरण मरणानन्तरम् आत्मा अस्ति वा न वा इत्यस्य यस्य कस्यापि ज्ञानम् संभाव्यते तत् भवति संभाव्यते त्वयि संभाव्यते भवानेव वदति सुविज्ञेयो नास्ति इति सर्टिफै करोति अतीव गंभीर विषयः मास्तु इति भवान् कीदृशः वक्ता चास्य त्वादृगण्यो न लभ्यः कुतः डिपार्टमेंटल इंचार्ज आफीसर भवान् वर्तते कलेक्टर एव जानाति तस्य जिल्ला मध्ये कति ग्रामाः सन्ति कलेक्टर इन्फॉर्मेशन कलेक्टर कृते भवति भवतः अस्माकं सकाशे न भवति अत्र कलेक्टर स्थाने किं न जानामि भारतदेशे कलेक्टर इति कथयन्ति खलु जिल्ला विषये ज्ञानं कस्य सेक्रेटरी एव जानाति काउंटी मध्ये किमस्ति किं नास्ति इत्यत्र रिकॉर्ड सर्वं रिकॉर्ड कीपर सह वर्तते अतः गवर्नमेंट अपि कुत्र अत्र काउंटी मध्ये किमपि जातं ह्यूस्टन काउंटी मध्ये किमपि जातं चेत् प्रेसिडेंट कं पृच्छति सेक्रेटरी एव पृच्छति किं जातं कियत् नष्टं संपन्नं कियत् क्लेशः संपन्नः इत्यादि तमेव पृच्छन्ति सः पुनः विषयं संगृह्य प्रतिपादयति अतः भवानेव मरणस्य आफीसर वर्तते सर्वान् स्वीकृत्य गच्छति कुत्र गच्छति किं करोति अस्ति वा न वा स्वीकृत्य गच्छति वा नो चेत् एवमेव विजिट् कृत्वा गच्छति वा भवानेव वक्तुं शक्नोति अतः वक्ता च अस्य त्वादृगण्यो न लभ्यो तर्हि किमर्थं द्वितीयं वरं पृच्छामि अतः मम वरस्य तुल्यः वरः नास्ति एव अतः अहं तदेव ज्ञातुम् इच्छामि देवताः अपि चिन्तयन्ति खलु देवतानामपि संशयः गंभीरः विषयः सुविज्ञेयो नास्ति अत एव खलु पृच्छामि सुविज्ञेयः अस्ति चेत् भवन्तं किमर्थं पृच्छामि स्वयमेव ज्ञास्यामि अतः सुविज्ञेयोपि नास्ति अतः एव पृच्छामि अपि च भवत्सदृशः टीचर अपि नास्ति द्वितीयः अत एव खलु पृच्छामि अतः नान्यो वरोस् वरः तुल्य एतस्य कश्चित् तदनन्तरं पुनः कथा प्रवर्तते शतायुषः पुत्र पौत्रान् वृणीष्व अस्य मैरेज एव न सम्पन्नः कुमारः वर्तते अस्य विवाहः एव न सम्पन्नः तथापि कामना भवितुम् अर्हति अतः अहं ददामि शतायुषः पुत्र पौत्रान् वृणीष्व न केवलं पुत्रपौत्राः तेषां पालनार्थं बहून् पशून् हस्ति हिरण्यम् अश्वान् पृच्छ यद्यत् लिस्टिङ्ग् अस्ति तत्सर्वं पृच्छ भूमेः महदायतनं पृच्छ वैट् हौस् सदृशं बृहत् प्यालेस् अपि पृच्छ अपेक्षते चेत् स्वीकरोतु स्वयं च जीव शरदो यावदिच्छसि सर्वेषां शतमानं भवति शतायुः पुरुषः इति शतसंख्या निश्चिता वर्तते मनुष्य मात्रस्य सामान्यस्य भवान् 300 वर्षाणि जीवितुमिच्छति स्वीकरोतु 500 वर्षाणि जीवितुमिच्छति स्वेच्छामरणं यावद्दूरं जीवितुमिच्छति तावद्दूरम् आयुः ददामि कुतः अस्यैव डिपार्ट्मेंट् हेड् इयेसु यावत्पर्यन्तं सः आयाति कोऽपि न गच्छति अतः स्वीकरोतु एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च न केवलं वित्तं चिरजीविका महाभूमौ नचिकेतस्त्वमेधि एतत् समग्रा भूमिः तत्र भवान् एधवृद्धौ तत्र यथेच्छं प्राप्नोतु कामानां त्वा कामभाजं करोमि यः यं कामं भवान् कामयते तं कामं भवते अहं दास्यामि सिद्धिर्भविष्यति अस्मभ्यः नचिकेतसः एव कृते एवम् उक्तवान् सः न तु अस्मान् नोक्तवान् किं कुर्मः ये ये कामा दुर्लभा मर्त्यलोके मनुष्यलोके ये कामाः दुर्लभास्सन्ति नाम एतत् सर्वं प्रतिपाद्य आत्मविषयकविचारस्य महत्त्वं विधान्तरेण प्रतिपादयति वयं प्रायः मनुष्याः सर्वे अत्र संलग्ना भवन्ति अत एव आत्मानं न प्राप्नुवन्ति कथनस्य तात्पर्यम् अर्थवादः इत्युच्यते स्तुत्यर्थम् इति ब्रह्मविद्यायाः स्तुत्यर्थम् अत्र एतत् सर्वं किञ्चित् विस्तरेण वर्तते अर्थवादः किञ्चित् ब्रह्मविद्यायाः माहात्म्यं विधान्तरेण कीर्तयति
ఏ కామా దుర్లభా మర్త్యలోకే సర్వాన్ కామాన్ ఛందత ప్రార్థయస్వ. ఛందత ఇత్యుక్తే అకార్డింగ్ టు యువర్ విష్ ప్రార్థయస్వ అపృచ్ఛ యథేచ్ఛం పృచ్ఛ సంజాత సాధు తర్హి ఇదం సమర్పయామ. ఏవమేవ పరంతు ఏకం నిమేషద్వయే క్వచిత్ ఆగత్య వయం పరిత్యజామ. సమాధానం నచికేత సహ పశ్యన్ నవిత్ 27 నవిత్తేన తర్పణీయో మనుష్య ఏతే ఏతాని సర్వాణి వాక్యాని భూయో భూయ గ్రంథేషు అస్మాకమపి అపేక్షితాని. అత బహు సుందరాణి యద్యపి వయం కించిత్ వేగేన గచ్చామః సరళాసన్ నవిత్తేన తర్పణీయో మనుష్య వయం చింతయామః ఐశ్వర్యాదినా తృప్తిర్భవతి ఇది శాశ్వతికం సత్యం. ధనాదినా కస్యచిదపి తృప్తిః లోకే భవితుం నార్హతి. ఆత్మజ్ఞానేనైవ సంతోష శాశ్వతిక సంతోష శాశ్వత తృప్తిర్జాయతే ఇతి వక్తుం నవిత్తేన తర్పణీయో మనుష్యో లప్స్యామహే విత్త మద్రాక్ష్మ చేత్వా భవంతం దృష్టవంతశ్చేత్ స్వయమేవ ధనమాగమిష్యతి. భవతా దేయమిత్య యమసదృశ దేవత సాక్షాత్కారః జాతః తర్హి కిమర్థం పునః ధనమపి ప్రష్టవ్యం వా. కేచన తత్ర గత్వా భగవత్ సకాశే గత్వా లాటరీ మమ కృతే ఆయాతు ఇతి కథయంతి. అరే భగవత్ సకాశే కృత్వా లాటరీ ప్రార్థనం కిమర్థం? సయేవ ఆగచ్చతి చేత్ సర్వం ఆగతం. తద్వద్ వదతి జీవిష్యామో యావదీశిష్యసిత్వం భగ భవాన్ యావదిచ్చతి తావత్ దూరం జీవిష్యామః వరస్తుమే వరణీయ సయేవ. వరస్తుమే వరణీయ సయేవ సయేవ వరః మమ వరణీయో వర్తతే. అనంతరం వదతి నాణ్యం వరం నచికేతా వృణీతే ఇతోపి హై స్టాండర్డ్ నమ స్వకీయం నామ స్వయం ప్రతిపాదయతి. ఇత్యుక్తే తావత్ దూరం కుమారస్య సెల్ఫ్ నాణ్యం వరం పశ్యతు యోయం వరో గూఢమను ప్రవిష్టః నాణ్యం వరం నచికేతా వృణీతే. నచికేతాః ద్వితీయం వరం న ప్రక్ష్యతి. వృథా సమయస్య యాపనం మాస్తు ఇంటర్వెల్ సమయః ఆగతః అతః ఇదం తు సిద్ధం భవతా మమ ప్రశ్నస్యైవ సమాధానం వక్తవ్యం ఇతి నచికేతః. నచికేతాః దృఢో భవతి కుమారస్య. ఏతత్ నచికేతసః చారిత్ర్యం అతీవ సుందరం గంభీరం అతీవ దృఢమపి వర్తతే. తాదృశ దార్ఢ్యం యస్య వర్తతే స ఏవ బ్రహ్మజ్ఞానం ప్రాప్తుం శక్నోతి. ఇదమపి తత్ర అస్మాభిర్ అవగంతవ్యం. నాయమాత్మా బలహీనేన లభ్యః ఇతి కఠోపనిషద్దేవ ఆగమిష్యతి. కఠోపనిషద్ది సర్వాణి వాక్యాన్ని బహు వివేకానంద గ్రంథేషు బహువారం ఉల్లిఖితాన్ని భవంతి. బలహీనః ఆత్మజ్ఞానం ప్రాప్తుం న సమర్థః యస్య బలం వర్తతే స ఏవ బ్రహ్మజ్ఞానం ఆత్మజ్ఞానం ప్రాప్తుం శక్నోతి. యతః బలం ఇత్యుక్తే దేహబలం ఇది మనో సర్వ దేహబలమపి మనోబలమపి ఆత్మబలమపి నాయమాత్మా బలహీనేన లభ్యః నాయమాత్మా ప్రవచనేన లభ్యః. ఏతత్ సర్వం శాశ్వతికం సత్యం. బహు వక్తవ్యం తత్ర భవతి బహు చింతనీయం తత్ర భవతి. అత ఏవ దృఢత అపేక్షతే. అత ఏవ ఏకా మహిళా అపి వర్తతే గార్గీ ఇది సాపి తథైవ తస్యాః పతిః వదతి ఏతత్ ప్రశ్నం న పృచ్ఛతు భవతః శిరః అత్రైవ 1000 పీసెస్ మధ్య నష్టం భగ్నం భవతి ఇది అస్తు తథాపి అహం తదేవ పృచ్ఛామి. తాదృశ నిష్ఠా యస్య సా శ్రద్ధ. శ్రద్ధా శబ్దస్య అక్షరద్వయస్య ఏతావాన్ అర్థో వర్తతే. యస్య సా వర్తతే తస్మై బ్రహ్మ విద్య ప్రాప్తుం యోగ్యా భవతి. శ్రద్ధావాన్ లభతే జ్ఞానం ఇత్యత్ర శ్రద్ధావాన్ ఇత్యపి భగవతా తదర్థమేవ ఉక్తం వర్తతే. శ్రద్ధా నామ సామాన్య శబ్దో నాస్తి. ఏషా వర్తతే శ్రద్ధ. నో చేత్ అన్యజన ఇతోపి బహు ప్రలోభనాన్ని సంతి బహుదూరం ప్రలోభయతి యమః ఏనం బాలకం కథమపి అహం డైవర్ట్ కరోమి ఇది. పరంతు సహ నిశ్చిత్య ఆగతః కథమపి అహం మృత్యు సకాశాత్ ఏతద్ ఆత్మ విషయక విచారమేవ కర్తుం ఆగతః ఇది. తాదృశ దృఢజ్ఞానేన యః పరశు కరోతి
यहा सर्वदा अनुसंधानं करोति उपासनां करोति स एव ब्रह्म वेत्तुं शक्नोति यद्यपि सरलतया अहमस्मि इत्यत्र तु तदेव ब्रह्म परंतु तस्य सर्वे वदन्ति परंतु स्वरूप स्वरूप ज्ञानार्थं बहु प्रयत्नीयं वर्तते अपि च काव्यदृष्ट्या नान्यं तस्मान् नचिकेताः वर्णीते इति प्रथम पुरुषे अस्ति तत्र बहु सुन्दरं तत् रामोऽस्मि सर्वं सहे इति उदाहरणं वयम् अलङ्कारशास्त्रे वदामः रामोऽस्मि सर्वं सहे वैदेही तु कथं सहिष्यति अहादेवी धीरा भवा इति भवभूतेः प्रयोगः अहं रामः खलु जन्म आरभ्य दुःखमेव अनुभवितुम् उत्पन्नो वर्ते तस्मात् अहम् एतत् सर्वं दुःखं सोढुं शक्नोमि परन्तु सीता कथं दुःखम् एतत् सोढुं शक्नोति इति वदति तत्र रामः स्वयं यत्र यत्र वयम् आत्मनो नाम वदामः ध्वनिः एषः ध्वनिमर्यादा वर्तते अत एव श्रुतिमर्यादा वर्तते श्रुतावेव एतादृशध्वनेः प्रयोगः वर्तते नान्यं वरं नचिकेता वृणीते ब्यूटिफुल् अस्ति सौन्दर्यं तु भिन्नमेव बहु आनन्दप्रदं वर्तते कठोपनिषत् स उपदेशः सरल एव अत्र उपदेशे सर्वत्र सरल एव अस्तु पुनः मेलिष्यामः